ॐ शं शनीश्वराय नमः ॐ शनीश्वराय नमः ॐ शराय नमः ॐ शराय नमः शनीश्वराय नमः ॐ शनीश्वराय नमः ॐ शनीश्वराय नमः ॐ शराय नमः ॐ शं शनीश्वराय नमः ॐ शनीश्वराय नमः ॐ शनीश्वराय नमः ॐ शनीश्वराय नमः ॐ शं शनीश्वराय नमः ॐ शं शनीश्वराय नमः ॐ शनीश्वराय नमः ॐ शनीश्वराय नमः ॐ शं शनीश्वराय नमः ॐ शं शनीश्वराय नमः ॐ शनीश्वराय नमः ॐ शराय नमः ॐ शनि ईश्वराय नमः ॐ शं शनीश्वराय नमः ॐ शं शराय नमः ॐ शनीश्वराय नमः ॐ शनि ईश्वराय नमः ॐ शं शनीश्वराय नमः ॐ शनीश्वराय नमः ॐ शनीश्वराय नमः ॐ शश्वराय नमः शं शनीश्वराय नमः ॐ शं शनीश्वराय नमः ॐ शनीश्वराय नमः ॐ शनीश्वराय नमः ॐ शं शनीश्वराय नमः ॐ शं शनीश्वराय नमः ॐ शं शनीश्वराय नमः ॐ शं शश्वराय नमः ॐ शं शनीश्वराय नमः ॐ शं शनीश्वराय नमः ॐ शं शनीश्वराय नमः ॐ शं शराय नमः ॐ शं शनीश्वराय नमः ॐ शं शनीश्वराय नमः ॐ शनीश्वराय नमः शश्वराय नमः

शं शनीश्वराय नमः ॐ शं शनीश्वराय नमः ॐ शं शनीश्वराय नमः ॐ शं शनीश्वराय नमः ॐ नीश्वराय नमः ॐ शनीश्वराय नमः ॐ शनीश्वराय नमः ॐ शनीश्वराय नमः ॐ शं शनीश्वराय नमः शनीश्वराय नमः ॐ शनीश्वराय नमः ॐ शं शराय नमः शं शनीश्वराय नमः ॐ शं शनीश्वराय नमः ॐ शं शनीश्वराय नमः ॐ शं शनीश्वराय नमः ॐ शं शनीश्वराय नमः शनीश्वराय नमः ॐ शनीश्वराय नमः ॐ शनीश्वराय नमः ॐ शं शनीश्वराय नमः ॐ शं शनीश्वराय नमः ॐ शं शनीश्वराय नमः ॐ शं शराय नमः ॐ शं शनीश्वराय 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 नमः ॐ शनीश्वराय नमः ॐ शनीश्वराय नमः ॐ शनीश्वराय नमः शं शनीश्वराय नमः ॐ शं शनीश्वराय नमः ॐ शनीश्वराय नमः ॐ शनीश्वराय नमः ॐ शनि ईश्वराय नमः ॐ शं शनीश्वराय नमः ॐ शं शनीश्वराय नमः ॐ शनीश्वराय नमः ॐ शं शनीश्वराय नमः ॐ शं शनीश्वराय नमः ॐ शनीश्वराय नमः ॐ शराय नमः ॐ शनि ईश्वराय नमः ॐ शं शनीश्वराय नमः ॐ शं शराय नमः ॐ शनीश्वराय नमः ॐ शं शनीश्वराय नमः ॐ शं शनीश्वराय नमः ॐ शनीश्वराय नमः